दर्शनं देवदेवस्य दर्शनं पापनाशनं दर्शनं स्वर्गसोपानम् दर्शनं मोक्षसाधनम् दर्शनेन जिनेन्द्राणां साधूनां वन्दनेन च न चिरं तिष्ठति पापम् छिद्रहस्ते यथोदकम् पीतरागमुखं दृष्ट्वा पद्मराग समप्रवम् नैकजन्म पापम् दर्शनेन विनश्यति दर्शनं जिनसूर्यस्य संसारध्वान्तनाशनम् बोधनं चित्तपद्मस्य समस्तार्थप्रकाशनम्. दर्शनम् दर्शनं जिन सद्धर्मामृतवर्षणम् जन्मदाह विनाशाय वर्धनं सुखवारिदे जीवादितत्त्वप्रतिदर्शकाय सम्यक् त्व मुख्याश्च गुणाश्रयाय देवाय दिगम्बराय देवादिदेवाय नमोचिनाय चिदानन्तेकरूपाय चिनाय परमात्मने परमात्मप्रकाशाय